ऋषुरुवाच देवासुरमभूद्युद्धं पूर्णमब्धशतं पुरा महिषेऽसुरानामधीपे देवानाञ्च पुरन्दरे तत्रासुरैर्महावीर्यै देवसैन्यं पराजितं जित्वा च सकलान् देवा निन्द्रो भून्महिषासुरः ततः पराजिता देवा पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र जत्रेश गरुडध्वजौ यथावृत्तं तयुस्तद्वन् महिषासुरचेष्टितं त्रिदशा कथयामासु देवाभिभवविस्तरं सूर्येन्द्राग्निनीलेन्दूनां जमस्य वरुणस्य च अन्यसञ्चाधिकारांश स्वयमेवाधितिष्ठति सर्गान् निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्ता महिषेण दुरात्मना एतद्वः कथितं सर्व मम रारिविचेष्टितं शरणञ्च प्रपन्नास्मो वधस्तस्य विचिन्त्यताम् इत्थं निशम्य देवानां वचांसि मधुसूदन चकार कूपं शम्भुश्च भ्रीकुटिकुटिलाननौ कोटिकोपपूर्णस्य चक्रिणो वदनात् ततः निश्चक्राम महत्तेजो ब्रह्मणः शङ्करस्य च अन्यसाञ्चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेज तच्चैक्यं समगच्छत अतीव तेजसकूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र जालाव्याप्य दिगन्तरम् अतुलं तत्र तत्तेज सर्वदेव शरीरजम् एकस्थं तद्भुन्नारी व्याप्य लोकत्रयं तिसा यद्भुच्छा भवं तेज स्तेन जायत तन्मुखं जाम्येन च भवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्जुग्मं मध्यं चैन्द्रेण चाभवत् वारुणेन च जङ्घोरु नितम्बस्तेजसा भुव ब्रह्मणस्तेजसा पादौ तदङ्गुल्युर्कतेजसा वसूनाञ्च कराङ्गुल्य कौवरेण च नासिका तस्यास्तु दन्तसम्भूता प्राजापत्येन तेजसा नयनत्रितयं यज्ञे तथा पावकतेजसा भ्रुवौ च सन्धयोस्तेज श्रवणावनिलस्य च अन्यसाञ्चैव देवानां सम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजराशिसमुद्भवां तां विलोक्य मुदं प्रापु रमरा महिषार्दिता शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्ण समुत्पाद्य सचक्रतः शङ्खं च वरुणशक्तिं ददौ तस्यै हुतासनः मारुतो दत्तवांश्चापं बाणपूर्णे तथेषुधि वज्रमिन्द्रसमुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामयैरावतात् गजात् कालदण्डात् जमोदण्डं पाशाञ्चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलुं समस्तरोमकूपेषु निजरश्मिन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलं क्षीरोदश्चामलंहार मजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नुपुरो विमलौ तद्वत् ग्रैवेयकमनुत्तमम् अङ्गुरीयकरत्नानि समस्तासङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुञ्चाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम् अम्लान् पङ्कजां मालां शिरस्सुरसि चापराम् अदद जलधिस्तस्यै पङ्कजं चातिशोभनं हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददाव शून्यं सूरया पानपात्रं धनाधिप
शेषश्च सर्वनागेषु महामुनिविभूषितं नागहारं ददौ तस्मै धत्तेज पृथिवीमिमाम् अन्यैरोऽपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोच्चै षट्टहासं मुहुर्मुहुः तस्य नादेन घोरेण कृष्णमापुरितं नभ अमायताति महता प्रतिशब्दो महानभूत् चक्षुः सकलालोका समुद्रश्च च कम्पिरे रचाल वसुधा चेलु सकलाश्च महीधरा जयति देवाश्च मुदा तामूचु सिंहवाहिनीं तुष्टुवुर्मुनयश्चैनां भक्तिनम्रात्ममूर्तय दृष्ट्वा समस्तं संस्कुब्धं त्रैलोक्यममरारय सन्नद्धाखिलसैन्यास्ते समुत्स्थुरुदायुधा आकिमेतदिति क्रोधा दाभास्य महिषासुर अभ्यधावत तां सद्य मशेषैरसुरैर्वृतः स ददर्श ततो देवीं व्याप्य लोकत्रयं तिषा पादाक्रान्त्या न तद्भुवं किरीटोल्लिखिताम्बरां शोभिता शेषपातालं धनुर्जा निःशनेन तां दिशभुजसहस्रेण समन्ताद्वाप्य संस्थितां ततः प्रभविते युद्धं तया दिव्यासुरद्दिशां शस्त्रास्त्वयि बहुधा मुक्त्वयि राधिपीतदिगन्तरम् महिषासुरसेनानी चिक्षुराक्षो महासुर जुयुधे चामरश्चान्वै चतुरङ्गबलान्वित रथानामजुतैः षड्भिः रुदग्राक्षो महासुर अयुद्धताजुतानाञ्च सहस्रेण महाहनु पञ्चाशद्भिश्च नियुतैः रसिलोमा महासुर अजूतानां शतैः षड्भिः बाष्कलो जुजुधे रणे गजबाजी सहस्रौघै रणैकै परिवारितः वृतो रथानां कोट्टा च युद्धे तस्मिन्नजुद्धत बिडालक्षो जुतानां च पञ्चाशद्भिरथाजुतैः जुजुधे संयुगे तत्र रथानां परिवारित अन्ये च तत्राजुतसो रथनागहयैर्वृता जुजुधे संयुगे दिव्या सहस्तत्र महासुरा कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानाञ्च वृतुयुद्धे तत्राभून्महिषासुर तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा जुजुधु संयुगे दिव्या खड्गै परशुपट्टिशै केचिच्च चिक्षुपुशक्ति केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु ते तं हन्तुं पचक्रमु सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलवैव प्रजिच्छेद निजशस्त्रास्तवर्षिणी अनायस्तानना देवी स्तूयमानासुरशिवी मुमचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धोद्धतशटो दिव्या वाहनकेश्वरी चचारासुरसैन्येषु वनस्यैव हुतासना निःशासन्मुमुचे जंश्च युद्धमाना रणेऽम्बिका त एव सद्यसम्भूता गणा शतसहस्रश जुजुधुस्ते परशुभिः भिन्दिपालाशिपट्टिशै नाशयन्तो सुरगणान् देवी शक्त्युप्रविंहिता अवादयन्त पटहान् गणाशङ्खांस्तथा परे मेदगांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिविष्टिभिः खड्गादिभिश्च शतसु निजघान महासुरान् पातयामास चैवान्यान् घण्टासनविमोहितान् असुरान् भुवि पाशेन बन्धाचन्यानकर्षत केचिद्विधा कृतास्तीक्ष्णै खड्गपातैस्तथा परे विपथिता निपातेन गदया भुवि सेरते वेमुश्च केचिदुधिरं मुसलेन भृशं हता केचिन्निपातिता भूमौ भिन्नाशूलेन वक्षसि निरन्तरासरोघेन क्रीता केचिद्रणाजिरे
सेनानुकारिणः प्राणान् मुमुचुस्त्रिदशार्दनाः केषाञ्चित् बाहवच्छिन्ना छिन्नग्रीवास्तथा परे शिरंसि पितुरन्येषा मन्ये मध्ये विदारिता विच्छिन्ना जङ्घास्तपरे पितुर्भ्यां महासुराः एकबाहक्षिचरणा केचिद्देव्या द्विधा कृता छिन्नेऽपि चान्ये शिरसि पतिता पुनरुत्थिता कबन्धा जुजुधुर्देव्या गृहीता परमायुधा नन्द्रितुश्चापरे तत्र युद्धे तुर्जलयाश्रिता कबन्धा छिन्नशिरसा खड्गशक्त्यष्टिपानया तिष्ठ तिष्ठेति भासन्तो देवी मन्ये महासुरा पातितैरथनागाश्वैरसुरैश्च वसुन्धरा अगम्या सा भवत्तत्र जत्राभूत्संहारणः श्रोणितौघा महानद्यः सद्यस्तत्र विशुश्रुवु मध्ये चासुरसैन्यस्य वारणासुरवाजिनां शनेन तन्नहासैन्यमसुराणां तथाम्बिका निन्नेस्वयं यथा वह्निः स्त्रीणदारु महाचयं स च सिंहो महानाद मुत्सृजन्धुतकेसरः शरीरेभ्यो मरारीणा मशुनीव विचन्नति देव्या गणैश्चतैस्तत्र कृतं युद्धं तथासुरैः यथैषां तदसुरदेवा पुष्पवृष्टिमुचो दिवि इति मार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये महिषासुरसैन्यवध द्वितीयोऽध्यायः समाप्तम्। ॐ सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। ॐ श्री श्रीचण्डिके देवी भक्तानां मङ्गलं कुरु।